प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11:15 हैदराबादस्थे सरदार वल्लभभाई पटेल आरक्षकादम्याम् 18+200तमवर्षीयां भारतीय आरक्षिसेवायाः परवीक्षाधीनस्थ अधिकारिणां दीक्षान्तसमारोहं दृश्यश्रव्य इति अन्तर्जालीय संवादतन्त्रमाध्यमेन सम्बोधयिष्यति। प्रधानमंत्री नरेंद्र मोदी अमेरिका भारत रणनीति सहभागिता मंचस्य तृतीयं वार्षिकं शिखर सम्मेलनं दृश्यश्रव्य परान्तर्जालीय संवादमाध्यमेन समबोधयत्। पंचदिवसीय शिखर सम्मेलनस्य अस्य उद्घोषो वर्तते अमेरिका भारत नव समाह्वान सम्मुखीकरणमिति। प्रधानमन्त्रिणा भारते निवेशाय समामन्त्रिताः। भारतेन सीमवर्ती क्षेत्रेषु शान्तिस्थापनाय चीनदेशः कठोरतया प्रतिपादितः। प्रोक्तं भारतं शान्तिपूर्णरीत्या सर्वविषयान् समाधातुम् ईहते, अपि च सीमावर्ती क्षेत्रेषु स्थितिं सम्मुखीकर्तुम् उत्तरदायित्वपरं कार्यम् आचरणीयम्। स्थल सैन्य प्रमुखो जनरल मनोजः मुकुंद नरवणे द्विदिवसीयां लद्दाख यात्रायां वास्तविक नियन्त्रणरेखं निकषा वस्तुस्थितिं समीक्षते। बुधवासरे वायुसैन्य प्रमुखः एयर चीफ मार्शल भदौरियाः अपि पूर्वीय वायुसंभागे अग्रिम वायुस्थात्राणां यात्रां समपादयत्। बिहार राज्ये 6 सदस्यात्मकेन केन्द्रीय दलेन जलौघकारणेन विहिता हानिः समाकलिता। अधिकारिभिश्च साकम् अनुष्ठितानि उपवेशनानि। जलौघकारणेन दुष्प्रभावितजनैः साकं सम्मिल्य साहाय्योद्धारकार्याणि अभिज्ञातानि। दलमिदम् अद्य राज्यस्य प्रमुखसचिवेन आपत्प्रबन्धनाधिकारिभिः साकं सम्मेलनम् अनुष्ठास्यति। अपि च कोरोना इति वैश्विकसंक्रमणं विरुध्य भारतीयः संघर्षः प्रवर्ततेतरां। गत 24 होरावधौ पादोन-12 लक्षजनानां कोरोना परीक्षणं जातं। साम्प्रतं यावत् देशे 4.25 कोटि परीक्षणानि अंकितानि। 24 होरावधौ 8.68 जनाः रोगान्मुक्ताः। स्वास्थ्यलाभे 77% परिमितः परिष्कारः। प्रायः 63 लक्षसंख्याकाः जनाः रोगान्मुक्ताः। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11:15 हैदराबादस्थे सरदार वल्लभभाई पटेल आरक्षकादम्याम् 18+200तमवर्षीयां भारतीयारक्षिसेवायाः परिवीक्षाधीनस्थ अधिकारिणां दीक्षान्तसमारोहं दृश्यश्रव्य इति अन्तर्जालीय संवादतन्त्रमाध्यमेन सम्बोधयिष्यति। प्रधानमन्त्रिणा ट्वीट्मुखेन एतत् संसूचितम्। असौ अवोचत् यत् सितम्बर मासस्य 4 अहनि प्रातः 11:15 भारतीयारक्षिसेवायाः परिवीक्षाधीनस्थ अधिकारिणां दीक्षान्तसमारोहं दृश्यश्रव्य परान्तर्जालीयमाध्यमेन समबोधयिष्यामि। भारतीयारक्षिसेवायाः अस्माकं युवाधिकारिभिः साकं संवादाय समुत्सुकोऽस्मि। प्रधानमंत्री नरेंद्र मोदी अमेरिका भारत रणनीति सहभागिता मंचस्य तृतीयं वार्षिकं शिखर सम्मेलनं दृश्य श्रव्य परान्तर्जालीय संवादमाध्यमेन समबोधयत्। अगस्त मासस्य 31 दिनाङ्कादारभ्य 5 दिवसीय शिखर सम्मेलनस्य अस्य उद्घोषो वर्तते अमेरिका भारत नव समाह्वान सम्मुखीकरणम् इति। नैकानि समाह्वानानि उल्लेखयता प्रधानमन्त्रिणा मोदिना भारते निवेशक्रमे विभिन्नार्थिकलाभाः परिगणिताः। भारते निवेशाय आमन्त्रयता प्रधानमन्त्रिणा स्पष्टीकृतं यत् सार्वजनिक-निजक्षेत्रयोः अवसराः विद्यन्ते। Challenges in India. You have a government that believes in delivering results. A government for which ease of living is as important as the ease of doing business. You are looking at a young country with 65% population less than 35 years old. You are looking at an aspirational country
that has decided to take the nation the new heights. This at a time when we mark 75th years of independence. You are looking at a country with political stability and policy continuity. You are looking at a country with commitment to democracy and diversity. Come, be a part of this journey with us. वैश्विक समाह्वानम् आलक्ष्य प्रधानमंत्री अवोचत् यत् भारते वैश्विक संक्रमणं सफलतया सम्मुखीकुर्वता अस्य प्रसार प्रभावश्च न्यूनीकर्तुं स्वकृत पदक्षेपाश्च तेन उदीरिताः। तेन स्पष्टीकृतं यत् महामार्या अनया वस्तूनि प्रभावितानि न तु 330 कोटि भारतीयानाम् आशाकांक्षाः। प्रधानमन्त्रिणा आत्मनिर्भर भारतं प्रति भारतस्य सुदृढ संकल्पोऽपि तेन उल्लेखितः। 1.3 billion Indians have embarked on one mission to make an Atmanirbhar Bharat or self-reliant India. Atmanirbhar Bharat merges the local with global. It ensures India's strengths act as a global force multiplier. Time and again, India has shown that our goal is global good. Despite our large local needs, we did not shy away from our global responsibility. The responsibility of being the world's leading producer of generic medicines. We ensured constant supplies to the world. लद्दाख क्षेत्रस्य पूर्वीय दिग्भागे चीनेन सह समुपजात गतिरोधमालक्ष्य भारतेन कठोरतया प्रतिक्रिया उपस्थापिता। बृहस्पतिवासरे भारतेनोक्तं यत् पूर्वी लद्दाखे गत 4 मासेभ्यः सीम्नि संजात परिस्थितयः चीनस्य यथास्थितेः एकपक्षीय परिवर्तनस्य प्रत्यक्ष परिणामाः वर्तन्ते। वृत्तमिदं विदेश मन्त्रालयस्य प्रवक्त्रा अनुराग श्रीवास्तवेन साप्ताहिकान्तर्जालीय वार्ताहर सम्मेलने प्रख्यापितम्। तेन भणितं यत् वर्तमानस्थितिं निवारयितुं केवलं संवादः एव विकल्पो वर्तते। एवं च भारतं पूर्णतया शान्त्यै वर्तते प्रतिबद्धम्। अपि च कमपि विषयं भारतं संवादक्रमेण समाधातुम् ईहते। Is negotiations, both through the diplomatic and military channels. The Indian side is firmly committed to resolving all outstanding issues through peaceful dialogue. We therefore strongly urge the Chinese side to sincerely engage the Indian side with the objective of expeditiously restoring the peace and tranquility in the border areas through complete disengagement and de-escalation in accordance with the bilateral agreements and protocols. पाकिस्तानमालक्ष्य तेन स्पष्टीकृतं पाकिस्तानस्य दुष्प्रयासाः पुनरेकवारं धूलिसाद्भूताः। अपि च अशेषविश्वे पाकिस्तानस्य छद्मवेषः सर्वसमक्षोऽभवत्। प्रमुखरक्षाध्यक्षः जनरल विपिन रावतो न्यगदत् यत् भारतीयं सैन्यत्रयं कीदृशीमपि दुःस्थितिं सम्मुखीकर्तुं वर्तते सन्नद्धम्। We have our protocols in the way we want to ensure peace and tranquility along the borders. We have our border management protocols which have been signed between us and China right from 1993 onwards, and we have modified these protocols continuously. But of late we have been seeing some aggressive actions by the Chinese, but we are capable of handling these in the best suitable way. We have our tri-services, that is the Army, Navy and Air Force, capable of dealing with our threats along our frontiers. एकस्मिन् कार्यक्रमे पाकिस्तानमपि तेन कठोरतया सञ्चेतितं तत् राष्ट्रं दुस्साहपूर्वक प्रयासे विहिते सति मूल्यप्रदानाय अपि भवतु सन्नद्धम्। रक्षामन्त्री राजनाथ सिंहः शंघाई सहयोग संघटनस्य सामूहिक सुरक्षा
सन्धसङ्घटनस्य च रक्षामन्त्रिणा संयुक्तोपवेशने द्वितीयविश्वयुद्धस्य 75-वर्षपूर्तिस्मृतौ स्वतन्त्रराज्यीय राष्ट्रमण्डलसदस्यराष्ट्राणां संयुक्तोपवेशने भागग्रहणाय रूसदेशस्य राजधानीं मॉस्कोनगरं सम्प्राप्तः। अस्य वर्षस्य 5-दिनाङ्कं यावत् प्रचाल्यमाणायाः अस्याः यात्रायावधौ रक्षामन्त्री रूसदेशीय रक्षामन्त्रिणा जनरल सर्गेई शोइगु वर्येण साकं द्विपाक्षिकसहयोगार्थं परस्परहितविषयेषु चर्चाः विधास्यन्ते। केन्द्रीयमन्त्रिणा प्रकाश जावडेकरेण आध्यात्मिकगुरुणा जग्गी वासुदेवेन सह स्वीय दृश्यश्रव्यतन्त्रे वनभूमिविषये एवं च कृषकाणां हितार्थं वार्ता विहिता। सद्गुरुणा केन्द्रीयमन्त्रिणः नेतृत्वे कृषकेभ्यः वनभूमौ कृतकार्याणां प्रशंसा कृता। We changed the law in 2016, and after changing the law last year, we have distributed 49,000 crore rupees to the state governments, and now states are submitting their working plan, action plan, and we are approving them for making degraded forest also into a good forest. We have taken up a world's largest target of converting and restoring 26 million hectares of degraded land. That we have already taken upon as a challenge. And to that end, these CAMPA funds will be utilized. बिहार राज्ये 6 सदस्यात्मकेन केन्द्रीयदलेन जलौघकारणेन विहितहानिः समाकलिता। अधिकारिभिश्च साकम् अनुष्ठितानि उपवेशनानि जलौघकारणेन दुष्प्रभावितजनैः साकं सम्मिल्य साहाय्योद्धारकार्याणि अभिज्ञातानि। दलमिदम् अद्य राज्यस्य मुख्यसचिवेन आपत्प्रबन्धनाधिकारिभिः साकं सम्मेलनम् अनुष्ठास्यति। कोरोना इति वैश्विकसंक्रमणं विरुध्य भारतीयः संघर्षः प्रवर्ततेतराम्। अस्मिन् संघर्षे भारतेन नूतनैका सफलता वाप्ता। अधुना भारतं कोरोना संक्रमणस्य सर्वाधिकपरीक्षकेषु देशेषु विश्वस्य द्वितीयः देशः सम्भूतः। साम्प्रतं यावत् भारते 50,00,000-चतुःकोटितोप्यधिकजनानां परीक्षणानि विहितानि। गत 24 होरासु 68,000 रोगान्मुक्ताः। प्रायः 30,00,000-संख्याकाः जनाः रोगान्मुक्ताः। तत्रैव मृत्योः प्रातिशत्यमपि अपचीय 75.1 संजातम्। इस सप्ताह की जो 5 मुख्य बातें हैं वो ये हैं कि अब तक हमने देश में 4,50,00,000 से अधिक टेस्ट कंडक्ट कर लिए हैं। विश्व में अब केवल एक ही देश है जिसने कि हमसे ज़्यादा क्यूमुलेटिव टेस्ट्स किए हैं। पिछले 24 घंटों में 11 लाख से ज़्यादा टेस्ट देश में किए गए। 11,72,000 टेस्ट पिछले 24 घंटे में हुए। ये अपने आप में एक रिकॉर्ड है। रिकवर्ड पेशेंट्स जो हैं, जो लोग ठीक हो गए और भले चंगे हो गए, उनकी संख्या अब 29 लाख से भी अधिक हो गई है। 29,70,000 के लगभग पेशेंट्स हैं जो रिकवर हुए हैं। और देश में सिंगल डे की हाईएस्ट रिकवरी कल रिकॉर्ड की गई, जबकि 68,584 व्यक्ति रिकवर हुए। कर्णाटक राज्यस्य नैकेषु क्षेत्रेषु अतिवृष्टिः जाजायते। राज्य प्राकृतिक आपत् निरीक्षण विभागेन दक्षिणकर्णाटके उत्तरकर्णाटके च मध्यमवृष्टिः अनुमता। दक्षिण उत्तर कन्नड़ जनपदस्य उडुपी जनपदस्य च अतिवृष्टेः संचेतना प्रसारिता। राज्यस्य मुख्यमंत्री BS येदियुरप्पा वर्यः गतमासे बेलागवी विजयपुरा चेति जनपदयोः संजातहानिं समाकलयितुं वायवीयं सर्वेक्षणं व्यधात्। वार्ता संस्करणमेतत् सम्पद्यते। अधुना अभिनववार्ताभिः सह पुनरुपस्थास्यामः। भूयात् तावत् मङ्गलम्।